चंद्र स्तोत्र अथ श्री चंद्र स्तोत्रम्। ओम श्वेतांबर श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरोद्विबाहुः चंद्रो मृतात्मा वरदः शशाङ्कः श्रेयांसि महं प्रददातु देवः दधीश कतुषाराभं क्षीरोदानर्वसम्भवम् नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम् क्षीरसिन्धु समुत्पन्नो रोहिणी सहितः प्रभु हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते सुधामया यत्कर्णाः पोषयन्त्योषधीवनं सर्वान्नरसंहेतुतं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायता सर्वदोषघ्नं नमामिन्दुर्मुहुर्मुहुः। चन्द्रदेव कवचम्। अस्य श्रीचन्द्रकवचस्तोत्र महामन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रः प्रीत्यर्थे जपे विनियोगः। ध्यानम् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभम्। अथ चन्द्र कवचम्। शशिः पातु शिरोदेशं फालं पातु कलानिधि चक्षुषि चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं कृपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्द्रोऽखिलं वपुः। फलश्रुति एतद्विकवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्वेतांबरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरोद्विबाहुः चन्द्रो मृतात्मा वरदः शशाङ्कः श्रेयांसि महं प्रददातु देवः दधीश कतुषाराभं क्षीरोदानर्वसम्भवम् नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम् क्षीरसिन्धु समुत्पन्नो रोहिणी सहितः प्रभु हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते सुधामया यत्कर्णाः पोषयन्त्योषधीवनं सर्वान्नरसंहेतुतं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायता सर्वदोषघ्नं नमामिन्दुर्मुहुर्मुहुः। चन्द्रदेव कवचम्। अस्य श्रीचन्द्रकवचस्तोत्र महामन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रः प्रीत्यर्थे जपे विनियोगः। ध्यानम् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभम्। अथ चन्द्र कवचम्। शशिः पातु शिरोदेशं फालं पातु कलानिधि चक्षुषि चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं कृपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्को जानुनी सदा
अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्द्रोऽखिलं वपुः। फलश्रुति एतद्विकवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शशाङ्कः श्रेयांसि महं प्रददातु देवः। दधीश कतुषाराभं क्षीरोदानर्वसम्भवम् नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभु हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते। सुधामया यत्कर्णाः पोषयन्त्योषधीवनं सर्वान्नरसंहेतुतं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायता सर्वदोषघ्नं नमामिन्दुर्मुहुर्मुहुः। चन्द्रदेव कवचम्। अस्य श्रीचन्द्रकवचस्तोत्र महामन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रः प्रीत्यर्थे जपे विनियोगः। ध्यानम् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभम्। अथ चन्द्र कवचम्। शशिः पातु शिरोदेशं फालं पातु कलानिधि चक्षुषि चन्द्रमाः पातु श्रुति पातु निशापतिः। प्राणं कृपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धि जैवात्रिकस्तथा। करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः। मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्को जानुनी सदा। अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्द्रोऽखिलं वपुः। फलश्रुति एतद्विकवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शशाङ्कः श्रेयांसि महं प्रददातु देवः। दधीश कतुषाराभं क्षीरोदानर्वसम्भवम् नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभु हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते। सुधामया यत्कर्णाः पोषयन्त्योषधीवनं सर्वान्नरसंहेतुतं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायता सर्वदोषघ्नं नमामिन्दुर्मुहुर्मुहुः। चन्द्रदेव कवचम्। अस्य श्रीचन्द्रकवचस्तोत्र महामन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रः प्रीत्यर्थे जपे विनियोगः। ध्यानम् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभम्। अथ चन्द्र कवचम्। शशिः पातु शिरोदेशं फालं पातु कलानिधि चक्षुषि चन्द्रमाः पातु श्रुति पातु निशापतिः। प्राणं कृपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धि जैवात्रिकस्तथा। करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो
नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्द्रोऽखिलं वपुः फलश्रुति एतद्विकवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत् श्वेताम्बरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शशाङ्कः श्रेयांसि महं प्रददातु देवः दधीश कतुषाराभं क्षीरोदानर्वसम्भवम् नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभु हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते सुधामया यत्कर्णाः पोषयन्त्योषधीवनं सर्वान्नरसंहेतुतं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायता सर्वदोषघ्नं नमामिन्दुर्मुहुर्मुहुः चन्द्रदेव कवचम् अस्य श्रीचन्द्रकवचस्तोत्र महामन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रः प्रीत्यर्थे जपे विनियोगः ध्यानम् समं चतुर्भुजं वन्दे केयूर्मुकुटोज्ज्वलं वासुदेवस्नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभम् अथ चन्द्र कवचम् शशिः पातु शिरोदेशं फालं पातु कलानिधि चक्षुषि चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं कृपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्द्रोऽखिलं वपुः फलश्रुति एतद्विकवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत् श्वेताम्बरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शशाङ्कः श्रेयांसि महं प्रददातु देवः दधीश कतुषाराभं क्षीरोदानर्वसम्भवम् नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभु हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते सुधामया यत्कर्णाः पोषयन्त्योषधीवनं सर्वान्नरसंहेतुतं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायता सर्वदोषघ्नं नमामिन्दुर्मुहुर्मुहुः चन्द्रदेव कवचम् अस्य श्रीचन्द्रकवचस्तोत्र महामन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रः प्रीत्यर्थे जपे विनियोगः ध्यानम् समं चतुर्भुजं वन्दे केयूर्मुकुटोज्ज्वलं वासुदेवस्नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभम् अथ चन्द्र कवचम् शशिः पातु शिरोदेशं फालं पातु कलानिधि चक्षुषि चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं कृपाकरः पातु मुखं कुमुदबान्धवः
पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्द्रोऽखिलं वपुः फलश्रुति एतद्विकवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत् श्वेताम्बरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शशाङ्कः श्रेयांसि महं प्रददातु देवः दधीशकतुषाराभं क्षीरोदानर्वसम्भवम् नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभु हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते सुधामया यत्कर्णाः पोषयन्त्योषधीवनं सर्वान्नर्सहेतुतं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायता सर्वदोषघ्नं नमामिन्दुर्मुहुर्मुहुः चन्द्रदेव कवचम् अस्य श्रीचन्द्रकवचस्तोत्र महामन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रः प्रीत्यर्थे जपे विनियोगः ध्यानम् समं चतुर्भुजं वन्दे केयूर्मुकुटोज्ज्वलं वासुदेवस्नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभम् अथ चन्द्र कवचम् शशिः पातु शिरोदेशं फालं पातु कलानिधि चक्षुषि चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं कृपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्द्रोऽखिलं वपुः फलश्रुति एतद्विकवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत् श्वेताम्बरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शशाङ्कः श्रेयांसि महं प्रददातु देवः दधीशकतुषाराभं क्षीरोदानर्वसम्भवम् नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभु हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते सुधामया यत्कर्णाः पोषयन्त्योषधीवनं सर्वान्नर्सहेतुतं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायता सर्वदोषघ्नं नमामिन्दुर्मुहुर्मुहुः चन्द्रदेव कवचम् अस्य श्रीचन्द्रकवचस्तोत्र महामन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रः प्रीत्यर्थे जपे विनियोगः ध्यानम् समं चतुर्भुजं वन्दे केयूर्मुकुटोज्ज्वलं वासुदेवस्नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभम् अथ चन्द्र कवचम् शशिः पातु शिरोदेशं
फालं पातु कलानिधि चक्षुषि चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं कृपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धि जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्द्रोऽखिलं वपुः फलश्रुति एतद्विकवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत् श्वेताम्बरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शशाङ्कः श्रेयांसि महं प्रददातु देवः दधीश कतुषाराभं क्षीरोदानर्वसम्भवम् नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभु हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते सुधामया यत्कर्णाः पोषयन्त्योषधीवनं सर्वान्नर्सहेतुतं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायता सर्वदोषघ्नं नमामिन्दुर्मुहुर्मुहुः चन्द्रदेव कवचम् अस्य श्रीचन्द्रकवचस्तोत्र महामन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रः प्रीत्यर्थे जपे विनियोगः ध्यानम् समं चतुर्भुजं वन्दे केयूर्मुकुटोज्ज्वलं वासुदेवस्नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभम् अथ चन्द्र कवचम् शशिः पातु शिरोदेशं फालं पातु कलानिधि चक्षुषि चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं कृपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धि जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्द्रोऽखिलं वपुः फलश्रुति एतद्विकवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत् श्वेताम्बरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शशाङ्कः श्रेयांसि महं प्रददातु देवः दधीश कतुषाराभं क्षीरोदानर्वसम्भवम् नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभु हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते सुधामया यत्कर्णाः पोषयन्त्योषधीवनं सर्वान्नर्सहेतुतं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायता सर्वदोषघ्नं नमामिन्दुर्मुहुर्मुहुः चन्द्रदेव कवचम् अस्य श्रीचन्द्रकवचस्तोत्र महामन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रः प्रीत्यर्थे जपे विनियोगः ध्यानम् समं चतुर्भुजं वन्दे केयूर्मुकुटोज्ज्वलं
वासुदेवस्नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभम् अथ चन्द्र कवचम् शशिः पातु शिरोदेशं फालं पातु कलानिधि चक्षुषि चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं कृपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्द्रोऽखिलं वपुः फलश्रुति एतद्विकवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत् श्वेताम्बरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शशाङ्कः श्रेयांसि महं प्रददातु देवः दधीश कतुषाराभं क्षीरोदानर्वसम्भवम् नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम् क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभु हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते सुधामया यत्कर्णाः पोषयन्त्योषधीवनं सर्वान्नरसंहेतुतं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायता सर्वदोषघ्नं नमामिन्दुर्मुहुर्मुहुः चन्द्रदेव कवचम् अस्य श्रीचन्द्रकवचस्तोत्र महामन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रः प्रीत्यर्थे जपे विनियोगः ध्यानम् समं चतुर्भुजं वन्दे केयूर्मुकुटोज्ज्वलं वासुदेवस्नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभम् अथ चन्द्र कवचम् शशिः पातु शिरोदेशं फालं पातु कलानिधि चक्षुषि चन्द्रमाः पातु श्रुति पातु निशापतिः प्राणं कृपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्द्रोऽखिलं वपुः फलश्रुति एतद्विकवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत् इति चन्द्र कवचं सम्पूर्णम्।